श्री परमेश्वर नारिकायाः सिंहवाहिन्याः त्रिपुर धारण्याः भक्तानुग्रह कारण्याः अस्मिन् श्री सर्वशक्ति विनायक स्वामिनः श्री पेची अंबिकायाः श्री ब्रह्मशक्ति अंबिकायाः श्री चंदनमाली अंबिकायाः कर्पण्य स्वामिनः भैरव स्वामिनः इत्यादि सपरिवार देवतानां सहितस्य सहितायाः पेचीमन् इत्यादि नामालंकृत समस्त देवतानां अस्मिन् आलयस्य पुनरावर्तन जीर्णोद्धारण अष्टबन्धन महामंगलमढेय महाशान्तिक महामंगल वैभव कर्माङ्गम् अस्मिन् दिने धनुष्यबाण विशेष कुम्भामढेय पूर्वाङ्गत्वेन कलाकरधन पूजा दीपालङ्कार पूजा समये